अभिवर्तेना मणिना येनेन्द्रो अभिवावृधे तेनास्मान् ब्रह्मणस्पतेभिराष्ट्रय वर्धय अभिवृत्य सपत्नानभियानो अरातयः अभिप्रदन्यन्तं तिष्ठाभियोनो दुरस्यति अभित्वा देवस्साविताभिसोमो अवीवृधत अभित्वा विश्वा भूतान्याभिवर्तो यथा सासि अभिवर्तो आविभवः सापत्नक्षयाणो मणिः राष्ट्राय मह्यं बध्यतां सपत्नेभ्यः पराभुवे उदसौ सूर्यो अगादुदिदं मामकं वचाः यथाहं शत्रुः सान्यसपत्नः सापत्नः सपत्नक्षयाणो वृषाभिराष्ट्रो विषासहिः यथाहमेषां वीराणां विराजानिजनस्य च अभिवर्तेन मणिना येनेन्द्रो अभिवावृधे तेनास्मान् ब्रह्मणस्पतेभिराष्ट्रय वर्धय अभिवृत्य सपत्नानभियानो अरातयः अभिप्रदन्यन्तं तिष्ठाभियोनो दुरस्यति अभित्वा देवस्साविताभिसोमो अवीवृधत अभित्वा विश्वा भूतान्याभिवर्तो यथा सासि अभिवर्तो आविभवः सापत्नक्षयाणो मणिः राष्ट्राय मह्यं बध्यतां सपत्नेभ्यः पराभुवे उदसौ सूर्यो अगादुदिदं मामकं वचाः यथाहं शत्रुः सान्यसपत्नः सापत्नः सपत्नक्षयाणो वृषाभिराष्ट्रो विषासहिः यथाहमेषां वीराणां विराजानिजनस्य च अभिवर्तेन मणिना येनेन्द्रो अभिवावृधे तेनास्मान् ब्रह्मणस्पतेभिराष्ट्रय वर्धय अभिवृत्य सपत्नानभियानो अरातयः अभिप्रदन्यन्तं तिष्ठाभियोनो दुरस्यति अभित्वा देवस्साविताभिसोमो अवीवृधत अभित्वा विश्वा भूतान्याभिवर्तो यथा सासि अभिवर्तो आविभवः सापत्नक्षयाणो मणिः राष्ट्राय मह्यं बध्यतां सपत्नेभ्यः पराभुवे उदसौ सूर्यो अगादुदिदं मामकं वचाः यथाहं शत्रुः सान्यसपत्नः सापत्नः सपत्नक्षयाणो वृषाभिराष्ट्रो विषासहिः यथाहमेषां वीराणां विराजानिजनस्य च अभिवर्तेन मणिना येनेन्द्रो अभिवावृधे तेनास्मान् ब्रह्मणस्पतेभिराष्ट्रय वर्धय अभिवृत्य सपत्नानभियानो अरातयः अभिप्रदन्यन्तं तिष्ठाभियोनो दुरस्यति अभित्वा देवस्साविताभिसोमो अवीवृधत अभित्वा विश्वा भूतान्याभिवर्तो यथा सासि अभिवर्तो आविभवः सापत्नक्षयाणो मणिः राष्ट्राय मह्यं बध्यतां सपत्नेभ्यः पराभुवे उदसौ सूर्यो अगादुदिदं मामकं वचाः यथाहं शत्रुः सान्यसपत्नः सापत्नः सपत्नक्षयाणो वृषाभिराष्ट्रो विषासहिः यथाहमेषां वीराणां विराजानिजनस्य च
अभिवर्तेना मणिना येनेन्द्रो अभिवावृधे तेनास्मान् ब्रह्मणस्पतेभिराष्ट्रय वर्धय अभिवृत्य सपत्नानभियानो अरातयः अभिप्रदन्यन्तं तिष्ठाभियोनो दुरस्यति अभित्वा देवस्साविताभिसोमो अवीवृधत अभित्वा विश्वाभूतान्याभिवर्तो यथा सासि अभिवर्तो आविभवः सपत्नक्षयाणो मणिः राष्ट्राय मह्यं बध्यतां सपत्नेभ्यः पराभुवे उदसौ सूर्यो अगादुदिदं मामकं वचाः यथाहं शत्रुः सान्यसपत्नः सापत्नः सपत्नक्षयाणो वृषाभिराष्ट्रो विषासहिः यथाहमेषां वीराणां विराजानि जनस्य च यज्ञाधिश्रेष्ठतमं कर्म